पदसंख्या पदसंख्याकथनेन पदतत्त्वन्यासः सूचितः। पदाक्षरसंख्याकथनेन भूमिम् अन्तरिक्षं द्यौरित्यष्टौ अक्षराणि इति उक्तम् उपासनं सूचितं। क्व उक्तं? गायत्री ब्राह्मणे बृहदारण्यकोपनिषदि। चतुष्पात्वकथनेन पादोस्य विश्वाभूतानि अग्रे किं वर्तते? पादोस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि। एकस्मिन्नेव पादे संपूर्णं विश्वस्मिन् यत्किमपि भूतजातं वर्तते तत्सर्वम् एकस्मिन् पादे समाविष्टं। पादोस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि। अमृतं दिवि अंतरिक्ष दीप्युलोक इत्यादि तृतीयं पादद्वयम्। एवं चतुष्पात्वकथनेन सोऽयमात्मा चतुष्पात् इत्युक्तं चिन्तनं सूचितं। चतुर्विंशत्यक्षरात्वकथनेन अक्षरत्वकथनेन चतुर्विंशतितत्त्वात्मनोपासनम् उक्तम्। तो एवं गायत्र्या कतिविधा उपासना जाता? एका उपासना भवति ये पदाक्षर संख्या कथनेन अष्टाष्ट। भूमिरन्तरिक्षं द्यौत्यष्टाव अक्षराणि, गायत्री त्रिजगत्यष्टाव अक्षराणि, प्राणापानव्यानुदानित्यष्टाव अक्षराणि। एवं तत्र अष्ट अक्षरपरो अयम् अर्थः। चतुष्पात् कथनेन पादोस्य विश्वाभूतानि चतुष्पात्। अवत्र गायत्र्या त्रिपदी इति प्रसिद्धं। चतुष्पात् कुतस्मादापतितम्? चतुष्पात्वं भवति गायत्र्याः तुरीयं पादं गायत्र्या निगूढं वर्तते। तत्र रहस्यत्वात् न गोप्यते। केवलम् उपस्थानादिसमये तस्य विनियोगः क्रियते। तो कथं क्रियते भट्टजी? जानाति? गायत्र्यस्य एकपदी द्विपदी त्रिपदी चतुष्पदी गायत्र्या तस्याः उपस्थानम्। गायत्र्यस्य एकपदी द्विपदी त्रिपदी चतुष्पदी चतुष्पदी अपद्यसे नहीं पद्यसे नमस्ते यायतर प्रापदिति। एवं तो ये परो रजसी इति चतुर्थः पादः। तर्हि एव गायत्र्यसि एकपदे एक पद की प्रणवे अंतर्भाव की अपेक्षया एक पद। द्विपदी तत्र ये तत्त्वम् इति तद्वर्तते। तत् सवितुः इति पूर्वं यत् तत्पदम् आयाति तत् एकं पदम्। द्वितीयं भवति नः अस्माकं धियः बुद्ध्यादि साक्षित्वेन भवति द्वितीयं पदं त्वं पदार्थः। तो तत्त्वं पदार्थः द्वयव्यपेक्षया भवति गायत्र्याः द्विपदी। त्रिपदी तत्सवितुरेकः भर्गो देवः तृतीयः धियो यो नः तृतीयः। तो एवं त्रिपदी गायत्र्यस्य एकपदी द्विपदी त्रिपदी चतुष्पदी। तो चतुष्पदी कुतस्मादागता? चतुर्थः पदः निगृहीतम्। चतुष्पदी अपद्यसे चतुष्पद्यपद्यसे नहीं पद्यसे। अर्थ ये अत्र पद धातुः प्रापणार्थं भविष्यति। अस्य उपस्थाने धातुः प्रापणार्थं भवति न प्राप्यते। इदन्तया स्वात्माभेदेन एव अभ्युपगन्तुं शक्यते। इदङ्कारास्पदत्वेन प्राप्तुं न शक्यते। नहि पद्यसे न पद्यसे नहि पद्यसे नमस्ते तुरीयाय दर्शताय पदाय परो रजसे असौ वतः ओ। अत्र भवति चतुष्पात्वकथनेन। चतुष्पात्वं यद्यपि गायत्र्याः त्रिपदी इति प्रसिद्धं सर्वत्र, तो चतुष्पात्वं चतुष्पदी कथम्? एवमेव तुरीय गायत्रीम् आहत्य भवति चतुष्पदी। पादोस्य विश्वाभूतानि इत्यपि इत्युक्तं चिन्तनं सूचितं। चतुर्विंशत्याक्षरत्वकथनेन चतुर्विंशति अक्षराणि चतुर्विंशतितत्त्वानि कानि सन्ति? भवि भट्टजी। पृथिव्यप्तेजवायु आकाशः शुक्लस्पर्शरूपरसगन्धाः वाक्पाणिपादोपस्थपायुः पायवः श्रोत्रत्वचक्षुवारसनाघ्राणाः मनोबुद्धिचिन्तहङ्कारः पुरुषः।
गायत्र्याः तत् तत् सा वीतुर् इत्यादि 24 अक्षराणां येषु एव समन्वयः भवति। कथं? यदि एकपदी तर्हि एवं, द्विपदी तर्हि अनया रीत्या, त्रिपदी इति प्रसिद्धं, चतुष्पदी इति तत्र रहस्यपक्षे चतुर्थं पादम् अपि आहत्य भवति चतुष्पात्, और 24 अक्षरा गायत्री भवति 24 तत्त्वात्मकत्वात्। उक्तमर्धं संक्षिप्याः इत्थमिति सोमाग्निशब्दाभ्यां प्रकृतिपुरुषा उच्यते। न केवलं कारणमात्रमुच्यते किन्तु कारणात्मकं जगदप्युच्यते इत्याह। तदात्मकं जगत्, तदात्मकम् इत्युक्ते तदात्मकं तादात्म्यं भवति, तादात्म्यापत्तिर्भवति स्वात्म अन्तर्यामितया स्वात्मा भेदेन, अर्थात स्वयं एव सर्वव्यापकः परमात्मा 24 तत्त्वान् व्याप्नोति, स्वात्मा भेदेन बिभर्ति इत्येव अस्य संक्षिप्तो अर्थः। रसशब्दार्थमा रसवेदसारे सुनिष्ठित इत्युक्तां निष्ठां साङ्गमाः उषसि उषसि। एतावता गायत्र्या बहुविधाः अर्थाः, बहुविधाः उपासकी प्रकाराः, उपासना प्रकाराः अनूद्य इदानीं गायत्र्याः अनुष्ठान दैनन्दिनम् अनुष्ठानप्रकारम् उच्यते। उषसि उषसि चोत्थाय, उषस्युषसि चोत्थाय कृतशौचविधिर्द्विजः, द्विजः लब्धसावित्र्यजन्मः। उषसि श्वः भूते, उत्थाय निद्रां परित्यज्य, निद्रां समापय्य, वेदसारे सुनिष्ठित इत्युक्तां निष्ठां साङ्गमाः उषसि उषसि। देखो, सुधीर इति ऋष्यादिन्यास स्थानं मुक्त स्मर अथवा तारादि व्याप्तिं जाता। उषसि श्वभूते उत्थाय किं क्रियते? दन्तानां धावनं चैव जिह्वानि निरलेखनादिकं कृत्वा स्नात्वा समाचम्य मन्त्रपूतेन वारिणा सर्वादौ दन्तधावनं। तत्र कृतशौच भेदशौच इति तु अवचनेनैव उवाच। तत्र शौचादिप्रसङ्गाः एकालिङ्गागुदित्रिस्र तथा वामकरे 10 उभयो 12 प्रोक्तं पादयो त्रिः मतं। तत्र स्ववेदशाखानुरोधेन स्व आनिकपद्धतिम् अनुसृत्य यस्य यादृशं शौचाचारप्रसङ्गः तादृशः विधेयः। शौचादिकं विधाय दन्तकाष्ठं भक्षित। दन्तकाष्ठं चतुर्वर्णानां कृते पृथक् वर्तते। 12 ब्राह्मणस्य, 8 दशाङ्गुलं राजन्यानाम्, 8 क्षत्रियाणाम्, अन्येषां न विधीयते। तत्र दन्तधावनं चैव, दन्तधावनं कृत्वा तस्य छेदनं कृत्वा तस्य अर्धेन दन्तकाष्ठेन जिह्वायाः लेखनं क्रियते, उल्लेखनं जिह्वायाः कृत्वा स्नात्वा समाचम्य मन्त्रपूतेन वारिणा। तदनन्तरं स्नात्वा मन्त्रपूतेन वारिणा स्नानं कुर्यात्। तत्र यदि नद्यादौ तडागादौ क्रियते अस्य प्रसङ्गः, यदि केवलं गायत्र्या उपासना क्रियते तर्हि देवी भागवते अस्य आहनिककृत्यम् अतीव शोभनं वर्तते। नो चेत् आहनिकसूत्रावली यद्वा इदानीं कैश्चित् प्रकाशितं नित्याच कर्मठगुरु, कर्मठगुरु इत्यस्मिन्नपि वर्तते दैनन्द सन्ध्यावन्दनादि शौचाचार संध्यावन्दनादिकं मन्त्रपूतेन वारिणा आपोहिष्ठा मयाद्याभिर्ऋग्भिस्ताभिः ऋग्भिः त्रिस्त्रिभिरेव च अभ्युक्ष्य शुद्धदेह सन्नपः पीत्वा समाहितः। ये संक्षिप्त अस्मिन् वर्तते। तो अस्य अनुसरणं ये केवलं दिङ्मात्रम् अत्र दीयते, तत्र आगमिकत्वाद् वैदिकः पक्षः अत्र किञ्चित् गौणं वर्तते। स्नानं कृत्वा स्नानानन्तरं पुनः आचमनं क्रियते मन्त्रपूतेन वारिणा। तत्र केशवाय नारायण ओम विष्णुर्विष्णुर्विष्णुर् हरिर्हरिर् हरिः इति यात्रा आचम्य आपोहिष्ठामया इत्यादिभिर्ऋग्भिः आपोहिष्ठामयः इति आपोहिष्ठामयोः तानवजेददातन महिरणाय चक्षसे यो शिवतोमूलत् तस्य वाजयते क्षितीर्यो मातरः तस्मा
अरङ्गमावः यशक्षाय जन्मध आपूजने जनः इति एभ्यः अभ्युक्षणं देहस्य अभ्युक्षणं क्रियते शुद्धदेहः सन् अपः पीत्वा समाहितः तदनन्तरम् आचम्य सत्यश्चेत्यनुवाकेन पुनराचम्य पूर्ववत् पुनः अस्य जलस्य पानं क्रियते अर्थात् आचमनं क्रियते सूर्यश्चेत्यनुवाकेन पुनराचम्य पूर्वम् सूर्यक्षमा मनुष्यमनुपदयश्य इति सर्वेभ्यः ज्ञातमेव अभ्युक्षशुद्धदेहः सन् आचम्य पुनः अभ्युक्ष्य गृहीत्वाञ्जलिना जलम् अञ्जलिना गृहीत्वा आदित्याय मुखो भूत्वा तद्गतात्मोऽर्थलोचना तद्गतात्मा आदित्यमण्डलान्तरवर्ति पुरुषः अहमेव इति तस्मिन् स्वात्माभेदेन आदित्यमण्डलान्तरवर्ति सुवर्णमयः पुरुषं स्वात्माभेदेन चिन्तयन् भवति तद्गतात्मा ऊर्ध्वलोचनः लोचनम् ऊर्ध्वं कृत्वा और वेदसारः गायत्री अथवा प्रणवः प्रणवं जपन् वेदसारः प्रणवः वेदसारः गायत्री तत्र वेदसार इति युक्ते वेदसार इत्यनेन गायत्री अपि निर्दिश्यते वेदसार इत्यनेन प्रणवः अपि निर्दिश्यते प्रणवः सर्ववेदानां सारतत्त्वप्रकाशकः तेन चित्तसमाधानं मुमुक्षूणां विधीयते वेदसारः प्रणवः अपि शास्त्रेषु वर्णितं वेदसारः गायत्री अपि वर्णितं वेदसारं जपन् ज्योतिर्मूलभूतं परात्पर ज्योतिं संस्मरन् हृदयस्थं सर्वलोकस्य मण्डलान्तरव्यवस्थिता चिन्तयन् परमात्मानं आपस्तदूर्ध्वं विनिक्षिपेत आपस्तदूर्ध्वं विनिक्षिपेत ये भवति प्रातःकाले जले निमग्नः सन्नेव एवं अर्घ्यं दीयते एनस्ताः प्रतिनिगलन्ति जगदाप्यायति आप्याययन्ति च तदप्रदक्षिण्यं कृत्य पुनराचम्य संयतः क्रमात् तारादिमन्त्राणां ऋष्यादीनि विन्यसे सुखी वस्य प्रणेता आद्यशंकराचार्यः भगवान् दक्षिणभारतीय आसीत् दक्षिणभारतीयरीत्या अत्र सन्ध्यावन्दनं प्रोक्तं विवरणकारश्च पद्मपादाचार्य महाभागः अपि दक्षिणभारतीयः आसीत् तत्र एवम् ऊह्य यदि गायत्र्याः पुरश्चरणानुष्ठानादिकं विधीयते तत्र स्ववेदशाखोक्तम् एव स्ववेदशाखोक्ता पद्धतिः अनुसर्यते अपि नैष्ठिकैः क्रमात् तारादिमन्त्राणां ऋष्यादि आदौ किं कुर्यात् ऊर्ध्वं निक्षिपेत् जलाञ्जलिः आदित्याभिमुखो भूत्वा परमात्मानम् आपस्तदूर्ध्वं विनिक्षिपेत् एवं जलाञ्जलिः उपरि निक्षिप्यते विधिपूर्वं तु अर्घ्यादिदाने यावत् सूर्य चतुरंगल उपरिष्टात् अर्घ्यपात्रम् आदाय अर्घ्यपात्र और ये स्थाली इत्यनयोः अन्तराले चतुरंगलम् एव व्यवधानं स्यात् यदि तिष्ठन्नेव दीयते तो तर्हि तु आमस्तकम् अर्घ्यपात्रम् उद्धृत्य तेन अर्घ्यं दीयते अत्र अस्मिन् पद्धत्यां केवलं सूर्याभिमुखः ऊर्ध्वं निक्षिप्यत एव हृत्सं सर्वस्य लोकस्य मण्डलान्तरवर्तितं चिन्तयन् परमात्मानम् आपस्तदूर्ध्वं विनिक्षिपेत् एनस्ताः प्रतिनिघ्नन्ति अनेन किं भविष्यति पाप्मनां नाशः भविष्यति एनः ता प्रतिनिघ्नन्ति जगदाप्यायन्ति च ततः प्रदक्षिणीकृत्य अनेन पाप्मनां नाशः भवति और जगदाप्यायन्ति च जगत्याः जगती तेन तृप्ता भवति यतो हि भगवान् सूर्यः सर्वभूतान्तरात्मा अतएव भगवते सूर्याय यत् अर्घ्यादिकं दीयते तत्सर्तेन सर्वेऽपि प्राणिनः तृप्ता भवन्ति ततः प्रदक्षिणीकृत्य पुनराचम्य संयतः प्रदक्षिणां विधाय आचम्य और तारादिमन्त्राणां ऋष्यादीन् विन्यसेत् प्रणवस्य किं भवति आदौ ऋषिरुक्त प्रजापति ऋषिः गायत्री छन्दः परमात्मा देवता प्रणवस्य यमदग्निभरद्वाज भृगुगौतम काश्यपाः तत्र ये प्रणवस्य दैवी गायत्री छन्द परमात्मा देवता
मोक्षे विनियोगः यत्वा। और सप्तविहारितीनां जमदग्नि भरद्वाज भृगु गौतम काश्यप विश्वामित्र वशिष्ठ वशिष्ठाः ऋषयः। गायत्री उष्णिक अनुष्टुप बृहति पंक्ति त्रिष्टुप जगति सप्त छंदांसी। सप्तार्चि सप्तार्चि सप्त सप्त अग्नयः अनिलः सूर्यो वाग्पतिः वरुणो वृषा वृषे देवा इति सप्तव्याहृतीनां देवता। सप्तव्याहृतीनां देवता भवति अर्चिः अनिलः सूर्यः वाक्पतिः बृहस्पतिः वरुणः वृषा विश्वे देवा एते भवन्ति सप्तव्याहृतीनां देवता। विश्वे देवा इति प्रोक्ता सप्तव्याहृति देवता। हरिन्मुखांसयोरुयुग्मेषु सोदरेषु क्रमान्यसे हृदये उरुयुग्मे उदरे क्रमात् तेषां न्यासं सप्तव्याहृतीनां न्यासं कुर्यात्। गायत्र्या प्रणवस्य जातः तदनन्तरं व्याहृतीनां जातः। इदानीं त्रिपदी गायत्र्याः ऋषिः विश्वामित्रः, ऋषिः छन्दः गायत्री छन्दः, सविता देवता, ब्रह्मा ऋषिः और गायत्री परमात्मा देवता। यत्र स्थानेषु पूर्वमुक्तेषु सतारा व्याहरतीरनसे। स्थानेषु पूर्वमुक्तेषु सतारा तारा प्रणवः व्याहृति सप्तव्याहृति। पूर्वोक्तेषु हृदय पूर्वोक्त स्थानेषु स्थानेषु पूर्वोक्तेषु हृदये मुखे अंशयुगे उरुयुगे उदरे एतेषां न्यासः क्रियते। स्थानेषु गायत्रीं शिरसा विद्वान् जप्यात् त्रिः स्यादुपासना। शिरसा गायत्रीं शिरसा विद्वान् शिरसा सह। अत्र शिरसा इत्युक्ते शिरसा सह इति अर्थः उच्यते। विद्वान् जप्यात् त्रिः स्यात् उपासना। त्रिप्रकारम् अस्य उपासना भवति। हृदयेधस्ततोर्ध्वं च महादिक्ष्वविसंयतः व्यापयेत् व्याहृति सम्यक् गायत्री च शिरोयुता। हृदयं हृदयात् उपरि हृदयात् अधः व्याहृतीनां व्यापकं कुर्यात्। सार्थं संस्मृत्य संजप्यात् त्रिविधं जपलक्षणम्। तो त्रिप्रकार ये यदा प्रोक्तं शर्मा महाभागेन तज्जपस्तदर्थभावनम्। तो अत्र अर्थं संस्मृत्य संजप्यः त्रिविधं जपलक्षणम्। जपः आम्रेडनम् अर्थभावना तृतीयः भवति अस्य व्यापकत्वस्य अनुसन्धानम्। आत्मनि अधश्चोपरि च दिग्भ्यस्ताः समुपानयेत् गायत्रीं पूर्ववज्जप्यात् स्वाध्याय विधिरीरितः। आत्मनि अधश्चोपरि च दिग्भ्यः ताः समुपानयेत् पूर्ववद् गायत्रीं जप्त्वा स्वाध्याय विधिरीरितः। अस्य स्वाध्याय विधि स्वाध्यायः पातञ्जलानां मते अस्मदादीनां मते धर्मशास्त्रमते स्वाध्याय सुवेदशाखायाः अध्ययनं भवति। पातञ्जलानां मते तपस्वाध्याय ईश्वर प्रणिधानात् वा इति सूत्रस्य व्याख्याने स्वाध्यायः भवति ये प्रणव गायत्री इत्यादीनां पवित्राणां मन्त्राणां जपः स्वाध्याय इति मन्यते। एतस्त्रयं त्रिशः कुर्यात्। त्रिशः त्रिसन्ध्यासु कुर्यात्। ऋजुकाय स्वनन्यधि ऋजुकायः समक्काय शिरोग्रीवः निरुश्वासः सविज्ञेयः प्राणायामो मनीषिभिः। अत्र निरुश्वासः अत्र यद्यपि अस्य उपरि यो संध्यावन्दनं तदतीव संक्षिप्तं वर्तते अनुष्ठाने। ध्यानस्य केवलस्यास्य व्याख्याने दर्शितक्रमः निरुश्वासः सविज्ञेयः प्राणायामो महर्षिभिः। तत्र निरुश्वासः अत्र प्राणायामः भवति प्रच्छदनविधारणाभ्यां वा प्राणस्य प्रच्छदनं विधारणम् अस्य नाम प्राणायामः। ध्यानस्य केवलस्यास्य व्याख्याने दर्शितक्रमः। ध्यानम् अत्र गायत्र्याः व्याख्यानम् एकार्थः पदद्विपरः अर्थः त्रिपदी इत्यर्थः अष्टाक्षरपरो अर्थः
सर्वान्ते चतुर्विंशति तत्त्वात्मका अर्था तत्र तदैव ध्यानम् अर्धध्यानम् तिर्व्याहृत्यादिमभ्यस्येत गायत्रीं संख्ययो सुधीः युक्तिव्याहृत्यादि अत्र व्याहृति त्रयम् उपकुर्वाणानां ब्रह्मचारिणां व्याहृति त्रयं भवति नैष्ठिकानां भवति व्याहृति सप्तकम् सप्तव्याहृत्युपेता गायत्री नैष्ठिकानां भवति शतं वात सहस्रं वा मन्त्रार्थगतमानसः पूर्वं प्रपञ्चयागोक्तान् गाणपत्यजपादिकान् लिपिन्यासादिकान् उक्त प्रपञ्चयागे अस्य सर्वादौ प्रपञ्चयागः आसीत् केनचित् स्मृतं कदाचित् तस्मिन् गाणपत्यजप इत्यादिकं पञ्चदेवतानां जप आसीत् तदनन्तरं लिपिन्यासादिकं कृत्वा ग्रहन्यासादिकं कृत्वा सन्निजर्ष्यादिकं निज ऋषि छंद देवता इत्यादि न्यासं विधाय तदनन्तरं पादसन्धि चतुष्कान्धो नाभि चतुष्कान्धो चतुष्क नाभि हृदय गल बाहुयुगे संध्या नासा गंड अक्षीकरण और भ्रूमत्सकेषु येषां न्यासं कुर्यात् वारुणेन्दवयाम्य प्राग ऊर्ध्वगेषु मुखेषु च क्रमेण वर्णान् विन्यस्येद् गायत्र्याः मन्त्रवित्तमः तदनन्तरं शिरोभ्रू नयनभक्तकण्ठेषु वै क्रमात् हरिन्नाभिगुह्यजान्वस्तादि पादेष्वपि पदान्यसेत् आदौ गायत्र्याः वर्णान् दिक्षु अर्थात् ता ता इत्यादि सा संध्या संधि पादयोः पादयोः संधि चतुः संधिषु चतुष्कान्धो नाभि हृदय गल गल गलदोः गलदोः बहिर्गलः अन्तर्गलः द्वयोः भुजयोः संधि आस्य भुजसन्धि स्कन्धयोः नासा मुखे नासा गंड कपोलयोः अक्षिणी कर्ण भ्रू मस्तकेषु तत्र सर्वं ता सा वि वे नमः तु नमः रुवा नमः रे नमः ण्यंग नमः एवं एतेषु सर्वेषु अङ्गेषु चतुर्विंशति अक्षराणां न्यासं कुर्यात् व्याहृतिः सम्यगिति बहिर्मुखाभिः मुद्राभिः जगत् सर्वं व्याहृतिभिः व्यापयन् इत्यर्थः समुपायनमन्तरमुखमुद्राभिः न्यासं व्यापनमानयनं च इत्यर्थः अविच्छेदेन त्रय ಅದು अक्षरवर्णन्यासः तदनन्तरं पदानां न्यासः तदनन्तरं किं भवति व्यापकं बहिर्जपप्रकारः न्यासः एवं कृत्वा तु सिद्ध्यर्थं गायत्रीं दीक्षितो जपेत् एवं न्यासादिकं विधाय दीक्षितः सन् गायत्रीं जपेत् अथ त्रिगुणिते प्रोक्ते विचित्रे मंडलोत्तमे शक्तिभिः प्राक् समुमुक्ताभिः सौरपीठं समर्चयेत् त्रिगुणिते सम सत्वाय नमः रम रसे नमः तम तमसे नमः एवं शक्तिभिः सौरं पीठं समर्चयेत् सौरं पीठ तत्र अग्नये नमः सूर्याय नमः चंद्रमसे नमः संसत्वाय नमः रमरसे नमः तम तमसे नमः तत्र सौरपीठं समर्च्य तस्मिन् तथा तत्र निक्षिप्य कलशं यन्त्रं निधाय निर्माय तस्योपरि कलशं संस्थाप्य यथा पूर्वोपचारात् गव्यैर्वा पञ्चविक्वाथ जलैर्वा पूरयेत् तथा पञ्चगव्येन पञ्चक्वाथ जलेन मंत्रो वर्णाक्षर वर्णौषधि जल वर्णौषधि क्वाथेन वा तं कलशं पूरयेत् तस्मिन्नावाह्य कलशे शक्तिमित्तं विचिन्तयेत् तस्मिन् कलशे घटस्थापने शक्तीनां चिन्तनं कुर्यात् मन्दाराभयरोचनाञ्जनजवा शाभैर्मुखैर्भिर्मुखं
रदनोद्यत मुकुटांगसंतत चतुर्विंचारण चित्रादनोः अभजे चारिगदा वयो गुणकपालाख्यौ च पाशाङ्कुशे अष्टाभीतिर्ददति भवेद भवदभीष्टोद्भाविनी तारिणी। उसे मंदार मंदारावय मंदार रोचना अंजन कृष्णम जवा रक्तम शुक्ल रक्तम आभै मुखै इंदु मध्ये मुक्ता विद्रुमहे मनिल धवलत्यस्यैवत्र अर्थांतरे एवं श्लोकः निर्मितं विद्या अब्जे चारिगदाब्जयो यद गुणकपालाख्यो च पाशाङ्कुशे अष्टाभि अष्टाभिः की भवेद भवेद भवद अभीष्टोद्भाविनी तारिणी गायत्री अत्र तारिणी बुद्ध्या गायत्र्या जपक्रिया संचिन्त्य भर्तारमिति प्रवाणां त्रिशक्तिमूर्ति प्रथमं समर्च्य संचिन्त्य भर्तार विष्णु रुद्र इत्यादीनाम् एतेषां प्रभाणां त्रिशक्तिमूर्तिः अर्थात गायत्री गायत्री लक्ष्मी सरस्वती प्रथमं समप्स्यर्च सरस्वती सरस्वती लक्ष्मी गौरी एतान् समप्स्यर्च आदित्य शक्त्याख्य चतुष्टयेन आदित्य शक्ति अग्रे वक्ष्यमाण प्रह्लादिनी प्रभा नित्या इत्यादीनां द्वितीयावरणे सूर्यं संचिन्त्य समर्च्य प्रह्लादिनीं प्रभां नित्यां विश्वभस्मद संज्ञिकां विलासिनी प्रभावत्यो जयां शांतां क्रमादि प्रह्लादिनी यजेत प्रभाम प्रभाम विश्वम्भर विलासिनी और जया शांता एतान चतुष्टय शक्ति चतुष्टयम द्वितीय आवरणे जपे तृतीय कांता दुर्गा सरस्वती विद्या रूपा विशाला व्यापिनी विमला तृतीय आवरणे तमोपहारिणी सूक्ष्मा विश्वयोनि जयावाहा पद्मालया परा शोभा बदलरूपा तृतीय चतुर्थे आवरणे एतेषां पूजनम् एतासां पूजनं कुर्यात् मातृभिः सारुणान्ताभिः षष्ठ्यादौ सप्तमी ग्रहैः षष्ठः भवति अरुणपर्यन्तं मातृकाक्षराणि भवन्ति अकारादि क्षकारान्तमातृका मातृकाक्षराणि और अरुणान्ताः अरुणः भवति भगवतः सूर्यस्य सारथी तद्वत् षष्ठ्याथो सप्तमी ग्रही षष्ठी और सप्तमी ग्रहेभ्य षष्ठ्याधौ षष्ठावर्णे सप्तमी सप्तमावर्णे ग्रहाणाम् अर्चना क्रियेत आदित्य पार्षदन्तैः अपि अष्टमिन्द्रादिभिः सुरैः तत्र आदित्यादि नवग्रहाणाम् और तस्य बहिरात् आदित्यादि पार्षदानां दण्डी मुण्डी इत्यादि पार्षदा भवन्ति आदित्यस्य आवृत्तिः कथिता चेति विधानं परमीदृशं गन्धादिभिर्निवेद्यान्तेन दिनेशं सम्यक् आचर्ये गन्धादिभिः सूर्यस्य पूजनं कृत्वा अथ पुनरमुमभिषिञ्चेत् संयतचित्तञ्च देशकाशिष्यम् अनेन जवादिकं विधाय तदनन्तरम् अर्चनादिकं कृत्वा तेन घटेन देशिकः शिष्यस्य अभिषेकं कुर्यात् कृतहुतविधिमपि विधिवद् विहितबलिं दत्तदक्षिणं गुरवे होमं कृत्वा बलिदानं विधाय गुरवे दक्षिणां दत्त्वा त्र्यक्षरीं जपेत् भूयस्त्वक्षरलक्षं गायत्रीं संयतात्मको जप्त्वा अक्षरलक्षं चतुर्विंशतिलक्षं संयतात्मको जप्त्वा जुहुयात् पायस दुग्धतरुसमद्भिरपि एकैकं त्रिसहस्रं मन्त्री समविभीष्टसिद्धये मुक्त्यै अक्षरसहस्रसंख्यं मुख्यतरे केवलैस्तिलै जुयात् चतुर्विंशतिसहस्र होमः भवति दुरितोच्छेदनविधये मन्त्री दीर्घायुषे च विशदमतिः आयुष्कामो जुहुयात् पायस सहविराज्यैः ये पायस हविः आज्यैः यद्वा केवलम् आज्य होम एव कुर्यात् दुर्वाभिः तिलाभिः सर्वैः त्रिसहस्रसंख्यैः मन्त्री होमं कुर्यात् अथवा तत्र वैकल्पिकेन यदि निष्कामः क्रियते त्रिमधुरसिक्तैररुणैः जुह्यात्
अरुणैः पुष्पैः जुह्यात् सरोरुहैरयुतम् नष्टश्रीरपु भूयो भवति मनोज्ञः यस्य श्री अर्थात यस्य लक्ष्मी नष्टा श्री यस्य निर्गता तादृशः अपि पुनः मनोज्ञः भवति अनेन होमेन जपेन होमेन मनोज्ञः समन्दिरं लक्ष्म्याः और लक्ष्म्याः निकेतनं भवति तस्य गृहे सर्वविधापि रिद्धिः समृद्धिः निवसति अन्याद्यर्धन्नैरपि पलाशैः ब्रह्मवर्चसैः जुह्यात् यदि अन्नम इच्छति अन्नेन होमं कुर्यात् यदि ब्रह्मवर्चस्विता कामः शास्त्रादिषु मम सम्यक् गतिः स्यात् और धारणा ध्यान तत्र धी धारणावती में मेधा स्यात् इति कामना स्यात् तेन पलाशपुष्पैः यद्वा पलाशसमितिः जुह्यात् सर्वैरेते जुह्यात् सर्वफलवाप्तिः यदि सर्वम् अन्नम् इच्छति ब्रह्मवर्चस्वितामपि इच्छति तर्हि सर्वेभिः सर्वं सर्वेभ्यः जुह्यात् तद्विजेश्वरो मतिवान् इति परमरहस्यम् इति परमरहस्यं वेदसारस्य सारं गदितमजसुशुद्धैः योगिभिर्ध्यानगम्यम् अमुमत जप होम ध्यान काले य एवं भजति सतु विमुक्तः कर्मभिर्मुक्तिमेतु एति एवं इति परमरहस्यं वेदसारस्य परमं सारं वेदसार गायत्री तस्य परमं सारं रहस्यं मया प्रोक्तं यः सुशुद्धैर्योगिभिः ध्यानगम्यं ये रहस्यं योगिना अस्माभिः तु भर्गोदेवस्य धीमहि भर्गोदेवस्य धीमहि वचोभिरुच्यते किन्तु योगिनः धीमहि इति वचोभिर्न कथयन्ति ते ध्यानम् एव अतएव उक्तं योगिभिर्ध्यानगम्यम् अमुमथ जप होम ध्यान काले य एवं जप होम ध्यान काले य एवं भजति स विमुक्तः सन् मोक्षा मुक्तः भवति और कर्मभिर्मुक्तिमेति कर्मणाम यद् अविद्या काम कर्म और कर्म फलयोः तारतम्यं तस्मै न वाद तो श्री प्रभुपादाचार्य कृते प्रपञ्चसारिणे 30 पटलाः अस्य गायत्र्यानन्तरं त्रिष्टुप् वै क्षत्रियवर्णेन उपासिक वर्णानाम् उपास्या त्रिष्टुप् इत्यस्य विचारः श्वः भविष्यति अस्मिन् केवलम् अध्ययनम् एव क्रियते भट्जी अस्य केवलम् अध्ययनं क्रियते यदि परीक्षा दीयते तो तत्र पृच्छ्यते स्वाधीतग्रन्थ दिशा गायत्र्याः त्रिविधो अर्थः एकाक्षरः द्विपदो अर्थः त्रिपदः चतुष्पदः अष्टपदार्थ चतुर्विंशति तत्त्वात्मको अर्थः विविच्यता तो तत्र अस्मिन् ग्रन्थे स्वाधीतग्रन्थदिशा प्रपञ्चसारे अधीतः अनुष्ठाने तु स्ववेदशाखोक्त रीत्या यथा गायत्र्या सन्ध्यावन्दनादिकं क्रियते तथैव अनुष्ठेय अस्मिन् बहु संक्षिप्तं वर्तते गायत्री पुरषण पद्धति अतीव आकरः ग्रन्थः अस्ति अच्छा अब चतुर्थे पटले श्री विद्याषोडशिकारणवे गायत्री उपकारा भवति एका भवति सूक्ष्मा गायत्री द्वितीया भवति स्थूला गायत्री तो ये एतावता प्रपञ्चसारे या गायत्री अस्माभिरधीता सा भवति स्थूला गायत्री स्थूल सारात्मिका गायत्री स्थूलात्मिका गायत्री सूक्ष्मा गायत्री भवति कादि पंचदशाक्षरी तत्र ककारादीनां वर्णानां तत्सवितु वरेण्यम् इत्यादि पदानां यथा लकारः श्रीविद्यान्तरवर्ती लकारः वर्तते तत्र धीमहि मही इति भवति पृथ्वीबीजं लकारः नः धियः प्रचोदयात् तत्र लेखायाः तत्र वर्णनं भवति एवं ककार एकार ईकार इति त्रिदेव परो अर्थः ब्रह्मा सरस्वती ए इति भवति विष्णु अर्थात धरणी वराह पृथिवी विष्णु धरा ई भवति ईकार हृल्लेखायाः अर्थः क ये भवति ब्रह्मा और ब्रह्माणि ईला भवति
लकारः पृथिवी ई भवति विष्णुः, विष्णुः धरा और हृलेखा भवति शिवयोः वाचकत्वम्। एवं प्रथमकूटस्य गायत्री पर्वतः। तो गायत्री एव सूक्ष्मा गायत्री वर्तते। तो अस्य सूक्ष्म गायत्र्याः विवेचनपरोऽयं ग्रन्थः नित्याषोडशी कारणवः। ये सूक्ष्मा गायत्री केषाञ्चित् कैश्चित् एव भाग्यवता प्राप्यते। स्थूला गायत्री उपनयनादि समये यद्वा व्रतबन्धादि समये सर्वेभ्यः ब्राह्मण क्षत्रिय वैश्यादिभ्यः ज्ञात एव। इदानीम् उपनयनं व्रतबन्धं विना बहवः जनाः जानन्ति। सर्वे गायनम् अपि कुर्वन्ति, महिलावः अपि। किन्तु सूक्ष्मा गायत्री कैश्चित् एव अधिगन्तुं शक्यते। भगवन् सर्वमाख्यातं मुद्राणां ज्ञानमुत्तमं वदेदानीं महादेव्या एकैकाक्षरसाधनम्। एतावता मुद्राणां सर्वसंक्षोभिणीम् आरभ्य सर्व तिखण्डीपर्यन्तानां मुद्राणां निरूपणं जातम्। किन्तु इदानीम् एकैकाक्षरसाधनं गायत्र्याः यद्वा अस्य त्रिताल्याः बालाम्बिकायाः मन्त्राणाम् एकैकस्य अक्षरस्य अपि साधनं भवति। आहत्य तु भवति एव त्रयाणां, किन्तु एकैकवाग्भवस्य, कामबीजस्य, बाडबीजस्य एकैकस्य साधनम् इदानीं वद अर्थात् मां ज्ञाप्यताम्। महाज्ञानं प्रभावं च व्याप्तिस्थानं भवं लयं स्थूलसूक्ष्मभेदेन शरीरे परमेश्वर शरीरे परमेश्वर स्वशरीरे एतेषां बीजाक्षराणाम् एकैकानाम् एकैकस्य अक्षरस्य स्थितिः क्व भवति। स्थूलशरीरे, सूक्ष्मशरीरे, कारणशरीरे हे परमेश्वर इति अत्र सम्बुध्यन्तम्। अस्य महाज्ञानं प्रभावं व्याप्तिस्थानं भवम् अर्थात् अस्य उत्पत्तिः और लयः कथं भवति अनेन त्र्यक्षरेषु एकैकेन अक्षरेण तत् कथं भवति इति मां प्रति ज्ञापय इति पार्वत्याः प्रश्नम्। एवं पूजाङ्गभूतमुद्रादशकप्रतिपादनपरं तृतीयं पटलं विवृश्य मूलविद्याङ्गभूतबीजत्रयव्याप्त्यादिप्रकाशनपटीयस्य एकसप्ततिसूत्रग्रथिते तुरीये पटले, अस्मिन् तुरीये पटले चतुर्थे पटले एकसप्ततिसूत्राणि अर्थात् श्लोकानि सन्ति। विमर्शनीयानि पदानि विमृश्यन्ते श्रीदेवी इत्यादि। सर्वं रचना प्रकार कलिविशेषानुक्रमम् उत्तमं पुरुषार्थ प्रदत्वात्। महादेव्या मंत्ररूपिण्या जगन्मातुः त्रिपुरा भट्टारिकायाः परविमर्श शरीरिण्या वरेण्यायाः एकैकाक्षर साधनम् एकैकम् अक्षराणां त्रयाणां साधनम् अर्थात् त्रिसृषु एकैकस्य अक्षरस्यापि पृथक् पृथक् साधनं भवति। महाज्ञानं महादेव्याः स्वरूपविषयं प्रभावं सामर्थ्यं व्याप्तिस्थानं व्याप्तिपदं भवम् उल्लासम् उद्गतिः उद्गमः लयं लयः विश्रान्तिः स्थूलसूक्ष्मविभेगेन स्थूलं वैखर्यात्मना स्थूलं मध्यमा पश्यन्तीभ्यां तो ये आसीत् तर्हिविमर्शनीकारस्य व्याख्यानम्। अर्थरत्नावलीकारेण चतुर्थे पटले टिप्पणं लिख्यते। भगवन् सर्वमाख्यातम् इति सर्वम् इत्यन्त अन्तर्बहिर्मुद्रा रचन बंधन प्रकार द्वयम् इति भावः। द्विप्रकार मुद्रा जाता। एकस्तु मुद्रा रचनं करपादादि अङ्गुल्यादि संयोगेन, द्वितीयः भवति मुद्रा बन्धनं। तत् मुद्रा बन्धनं मनसा व्यापारः। साहित्यरीत्या मुद्रा भवति वाक्ये साभिप्राय निवेशनम्। तो अभिप्राय निवेशनं तो वचोभिरेव भवति, मनसा एव भवति। तत्र करपादादि विक्षेपस्य करपादादि संयोजनस्य आवश्यकता नास्ति। रचनं बाह्यं बन्धनम् आन्तरं ज्ञानम् इति तदुभयगोचरं ज्ञानम्।
तत्मत्कृते वद मां ज्ञापय। इदानीं मूलविद्याया देव्याः एकैकाक्षरसाधनम् एकैकबीजसाधनं वद इत्यर्थः। महाज्ञानप्रभावम् इति महच्च ज्ञानं चेति महाज्ञानं तच्च वर्णाौ अकार हकारोपलक्षितौ महाज्ञानतत्प्रभावौ उपदिश्येते इति भावः। व्याप्तिस्थानम् इति तदुभयं शक्तिशिवरूपम् एकादशं पश्यन्ती रूपं धनमध्यमा वैखरी रूपाणाम् अक्षराणां व्याप्तिस्थानम् आश्रयस्थानं तदाश्रित्य तत्प्रवर्तनात् भवम् इति भवत्यस्मादिति भवः। पश्यन्ती रूपात् अक्षरसन्दर्भात् तदुत्तरप्रकारद्वय अक्षरसन्दर्भस्य उत्पत्ति इति भावः लयम् किमासीत् भवः। तदनन्तरं लयः लीयते अस्मिन् इति लयः मध्यमा वैखरी रूपं तदुभय अस्मिन्नेव पश्यन्ती रूपे लीयत इति भावः। स्थूलसूक्ष्मविभेदेन अत्र यथा भृतिहरिणा वाचां पश्यन्ती एव परा इति वाक् न स्वीकृता तस्याः प्रत्यक्षचैतन्याभिन्नत्वात् तद्वदिहापि अर्थरत्नावलीकारेण अपि त्रीणि एव लय इत्यस्मिन् वैखर्याः मध्यमायाः पश्यन्त्यां लयः इति प्रतिपादितम्। तदुभयकारणं पश्यन्ती रूपं परमित्यर्थात् सिद्धम्। तो सूक्ष्मवाग अनपायिनी सूक्ष्मवाग अनपायिनी बहुत ही पश्य एवं परसूक्ष्म स्थूल भेदेन शरीरे वर्णक्रमः संव्यवस्थितः इति प्रागीषत् सूचितं त्वया तदिदानीं प्रकटीकुरु हे परमेश्वर। एतावता भवता केवलं सूचनामात्रं दत्तं किन्तु अस्य भवता विस्तरः मत्कृते न ज्ञापितम्। इदानीं तस्य विस्तारं श्रोतुमिच्छामि। पार्वत्याः प्रश्नमाकर्ण्य ईश्वरः वदति शृणु देवी महाज्ञानं सर्वज्ञानोत्तमं परं येनानुष्ठितमात्रेण भवाब्धौ न निमज्जति। अर्थात मुख्यं प्रयोजनम् अस्य ज्ञानस्य मुख्यं प्रयोजनं मोक्ष एव। शृणु महाज्ञानं संसारक्लेशहरत्वात्। तत्र ज्ञानं भवति तर्कव्याकरणादिकं भवति शिल्पकृषि इत्यादि नानाविधाः तत्र ज्योतिषं छन्दः बहुविधं ज्ञानं भवति। तो तत्र महाज्ञानं अस्य ज्ञानस्य महत्त्वं भवति संसारक्लेशहरत्वात् एव अस्य महत्त्वम्। सर्वज्ञानोत्तमं सर्वेषां ज्ञानानाम् उत्तमम् अनुभवारूढत्वात्। सर्वाणि ज्ञानानि केवलं ज्ञायन्ते स्मृतिम् आश्रित्य सर्वे ज्ञानाः वाचं वाग्विषयाः और स्मृतिं वा स्मृत्वा प्रतिपाद्यन्ते। किन्तु अस्य अनुभवारूढत्वात् अस्य वक्ष्यमाणज्ञानस्य अनुभवारूढत्वात् अस्य उत्तमत्वम् उत्कृष्टत्वम्। तो अनेन ज्ञानेन किं भवति अनुष्ठितमात्रेण अनुसंहितमात्रेण भवाब्धौ न निमुच्यते। अर्थात् तस्य अनुष्ठानेन सर्वाधिकं फलं किं भवति मोक्षः। सर्वानर्थनिवृत्ति परमानन्दरूप मोक्ष एव सर्वाधिकं मोक्ष एव सर्वाधिकं फलं भवति तदनेन ज्ञानेन प्राप्यते। अर्थात् जीवन्मुक्तः भवति निमज्जति व्यवहरन्नपि संसारक्लेशं नानुभवति। एनं ज्ञानम् अवाप्य यथा जीवन्मुक्ताः सर्वथा व्यवहरन्नपि तत्र प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्वं। युक्तः अर्थात् आत्मनः स्वप्रकाशात्मना युक्तः तत्त्ववित् अहं किमपि न करोमि इन्द्रियाणीन्द्रियार्थेषु धारयन्निति वर्तते चिन्तयन् तद्वत् जीवन्मुक्तः भवति एनं ज्ञानम् आश्रित्य। संसारे एव निवसन् जनो व्यवहरन्नपि तत्र मोक्षः भवति सद्यो मुक्तिप्रसङ्गे तस्य तावदेव चिरं यावत् न विमोक्ष्यते। अथ
यद्वा इहेव तस्य प्रविलीयन्ति प्राणाः किन्तु जीवन्मुक्तिप्रसङ्गे यावत् तस्य जीवन्मुक्तिर्न भवति तावत् यावत् तस्य देहमुक्तिर्न भवति तावत् स मुक्त एव यतो हि तस्य देहादि अनात्मभूते देहादौ तस्य तादात्म्यं न वर्तते। प्रपञ्चे मिथ्या दृष्टिदार्ढ्यात् स जीवन्मुक्तः भवति इत्येव फलम् अस्य एकैक अक्षरस्य यद्वा आहत्य विद्यायाः अनुष्ठानस्य। संसारे एव निवसन् जनो व्यवहरन्नपि न बन्धनं तथाप्नोति परमपत्रे पयो यथा। ईश्वरप्रतिविज्ञायां सर्वोपमायं विभव इत्येवं परिजानतः विश्वात्मनो विकल्पानां प्रसरेति महेशतः। ईश्वरप्रतिज्ञां प्रोक्तं कि यः ईश्वरदशायाम् आपन्नः सदाशिवान्तर्मुखतया इदानीम् ईश्वरदशायाम् अवतीर्णः कः सिद्धः यद्वा महायोगी कथं जानाति सर्वं ममायम् अयं सर्वं विभवः मम एव एवं जानाति। तदानीं यदि पूर्वमेव विश्वात्मनो विकल्पानां प्रसरे विश्वविकल्पानां प्रसरेपि तस्य महेशता यथावत् वर्तते। सर्वो ममायं विभव इत्येवं परिजानतः। द्वितीयः सर्वो ममायं सदाशिवदशायां सर्वो ममायं विभव इत्येवं कथं जानाति यतो हि सर्वं मयि एव। यस्मिन् सर्वं यतः सर्वं यः सर्वं सर्वदश्च यः यश्च सर्वमयं सत्यं तस्मै सर्वात् आत्मनः सर्वात्मभावं जानाति। तत्र विश्वात्मनः विकल्पानां प्रसरः सदाशिवदशायां न भवति। कथं न भवति? सदाशिवे स्वकलान्ते लीयते सचराचरम्। सदाशिवे सप्तदशी सादाख्यकलायां सचराचरं प्रपञ्चं विश्वविकल्पानां लयः भवति। तो तत्र तु सर्वं ममायं विभवः इति तु स्पष्टम्, किन्तु विश्वात्मनः विकल्पानां प्रसरः तत्र न भवति। ततः किञ्चित् ततोपि ईश्वरदशायाम् आपन्नः इदानीं विश्वविकल्पानां प्रसरः अतः इदन्तायाः चैत्यजातस्य अतिरेकः वर्तते। तो तत्र प्रसरेपि तस्य महेशता सिद्धस्य यथावत् वर्तते इत्येव अत्र प्रोक्तं यत् येषाम् अनुष्ठितमात्रेण अस्य विद्यायाः अनुष्ठानेन अनुसंहितमात्रेण व्यवहरन्नपि संसारक्लेशं नानुभवति। कथं व्यवहरति? तत्र सर्वम् आत्मभूतं सर्वं एकत्वम् अनुपश्यतः तत्र को मोहः कः शोकः एकत्वम् अनुपश्यतः। उपनिषत्सु लिखितं तत्र को मोहः कः शोकः एकत्वम् अनुपश्यतः। स्वात्मव्यतिरिक्तं किमपि न जानाति। स्वात्मव्यतिरिक्तं यत्किमपि वर्तते तस्मिन्नपि तस्य इदङ्कारास्पदत्वं बुद्धिः न भवति। इदङ्कारास्पदत्वं तेन नोपलभ्यते। तत्रापि तस्य सर्वात्मभाव आत्मभाव एव प्रसरति। तो तस्य विकल्पानां प्रसरेपि महेशता यथावत् वर्तते। तत्र अहन्तायाः प्रतिनिन्दितया इदन्तायाः प्रसरः न भवति इत्यस्य तात्पर्यम्। भिन्नज्ञानग्रन्थीर्गतसन्देहः पराकृतभ्रान्तिः प्रक्षीणपुण्यपापो विग्रहयोगीप्यसौ मुक्तः। परमार्थसारे तस्य ज्ञानग्रन्थिः लिख्यते। ग्रन्थिर्गतसन्देहः सन्देहः भवति पराकृतभ्रान्तिः। अत्र सन्देहः इत्यस्य भवति संशयः सन्देहः पराकृतभ्रान्तिः भ्रमः अपाकृतः। पुण्यपापयोः व्यवस्था तत्र प्रक्षीणा क्रियते। पुण्यो विक्षीयते पाप्मा अपि क्षीयन्ते। विग्रहयोगेभ्यसो मुक्तः। विग्रहेऽपि योगः मुक्तः योगेऽपि मुक्तः। अग्न्यविदग्धं बीजं यथा अग्निभर्जितप्रायः भरिता धान्या न प्ररोहाय कल्पते इति श्रीमद्भागवते वर्तते। तो अग्न्यविदग्धं बीजं यथा प्ररोहा असमर्थकामेति तद्वत् ज्ञानाग्निदग्धम् एव कर्म न जन्मप्रदं भवति। ये परमार्थसारः ये काश्मीरकाणां परमार्थसारः। शृणुदेवी इत्यादि महाज्ञानं परम प्रकाश विमर्शरूपस्य
वर्णक्रमादि भूत उपशान्त्यैः उपश्यन्ति भूत पश्यन्ति मयस्य शिवस्य स्वरूपज्ञानम् इति भावः सर्वज्ञानोत्तमम्। महाज्ञानं सर्वज्ञानोत्तमं सर्वेषां तत्त्वज्ञानानां मध्ये एतदेव उत्तमं संसारमोचकत्वात्। तेन सा विद्या या विमुक्तये। तत्र विद्या इति पदेन तर्कव्याकरण न्याय तर्कव्याकरणशिल्प इत्यादि विद्यानाम् असङ्ख्याकाः सन्ति। चतुष्षष्टि कलाः भवन्ति, अष्टादश विद्यास्थानानि भवन्ति। तत्र सर्वज्ञानोत्तमोत्तमम् इति युक्ते सति संसारमोचकत्वं भवति सर्वोत्तमं। सा विद्या या विमुक्तये येन येन अनुष्ठितमात्रेण संसारसागरे निपतति, कथं न निपतति, कथं संसारसागरे न निमज्जति इत्यस्य उपोद्बलकत्वेन ऋजुविमर्शि अर्हरत्नावलीकारेण अस्य ईश्वरप्रतिविज्ञायाः श्लोकः उदाहृतः। विश्वविकल्पानां प्रसरेऽपि महेशः त्रिपुरा परमाशक्तिराद्या जातादितः प्रिये स्थूलसूक्ष्मविभेदेन त्रैलोक्योत्पत्तिमात्रिका। तो अस्य उपोद्घातः वक्ष्यमाणविद्यायाः एकैकस्य अक्षरशः वर्णशः अस्य अनुष्ठानादिप्रकारं वक्ष्यमाणः अत्र अनुष्ठानादिप्रकारं प्रतिपादयन् सर्वादौ अस्य उपोद्घात इति रूपेण भगवत्यास्य प्रतिपाद्या त्रिपुराम्बिकायाः एकेन अस्मिन् श्लोके महात्म्यं प्रतिपाद्यते। त्रिपुरा परमाशक्तिः आद्या जातादितः प्रिये स्थूलसूक्ष्मविभेदेन त्रैलोक्योत्पत्तिमात्रता। त्रिपुरा परमाशक्ति सर्वोत्कृष्टत्वात् आद्या प्रथमोन्मेषरूपा जाता व्यक्तिंगता आदितः जातादितः प्रिये आदितः जाता सर्वादौ सृष्टिप्रपञ्चस्य सृष्टिक्षोन्मेषस्य पूर्वमेव भगवतः स्वातन्त्र्यशक्ति इच्छाशक्ति वा पूर्ववर्तिनी वर्तते। अत एव आदितः जाता स्थूलसूक्ष्मविभेदेन त्रैलोक्योत्पत्तिमात्रः। स्थूलविभेदेन कलातत्त्वभुवना अविधेय रूपार्थं सूक्ष्मरूपम् और वर्णपदक्रम अर्थात अत्र स्थूल इति पदेन प्रकाशाद्वा सूक्ष्म इति पदेन विमर्शाद्वा और अस्य भेदेन त्रैलोक्योत्पत्ति मात्रिका। त्रैलोकानां प्रमात्र प्रमाण प्रमेय इति लोकत्रयाणां उत्पत्ति हेतुभूता तयोर्विभेदेन अथवा स्थूल इति वैकल्पिकेन स्थूल कार्य पृथिव्याप्ते वायु आकाश इति उक्तं। त्रैलोक्योत्पत्ति मात्रिका कर्तृ करण कर्म व्युत्पत्त्या त्रैलोक्यालोकन त्रैलोक्यालोकन लोक्यात्मा प्रपंचः फट्त्रिंशत् तत्त्वसमुदायः त्रिलोक एव त्रैलोक्यं तस्योत्पत्तौ समुदये मातृभूता कारणभूता। तो अस्य अग्रे ऋषिवर्षिणी और अर्थरत्नावली दिशा अस्य अर्थः श्वः विचारयिष्यामः। कवलीकृतनिःशेष तत्तद्ग्रामस्वरूपिणी अस्यां परिणतायां तु न कश्चित् पर इष्यते। तत्त्वग्रामं कवलीकृत कवलं भवति यथा भोजनादिषु एकैग्रासः आत्मसात् क्रियते तद्वत् निःशेष तत्त्वग्राम यया कवलीकृतम्। ये चतुः किं भवति चतुर्विध क्रमः क्रमचतुष्टये सर्वादौ भवति उद्योग अवभास चरवण अलङ्ग्रासः भवति कवलीकरणम्। तो ये यथा देव्याः निःशेषतत्त्वग्रामः कवलीक्रियते तद्वद् योगिभिः अपि सम्पूर्णम् इदं यथा चैत्यजातं चैत्यं कवलीक्रियते। तत्त्वग्रामस्वरूपिणी अस्यां परिणतायां तु न कश्चित् परयिष्यते। तत्सर्वं यतोहि अस्मादेव यत् यन्न विसम्पृशन्ति अस्मिन्नेव सर्वं समाविष्टम् अनया एव सर्वम् अधिष्ठितम् अस्मिन्नेव सर्वं
अधिष्ठितं प्रतिष्ठितम् अस्याः परतरं किमपि नास्ति इत्येव अस्य अर्थः। श्वः विचारयिष्यामः। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्यविधायिने चिदानंद घरस्वात्म परमार्थावभास नारायण। आचार्य चरण कमले